इतने गुप्त और प्रचंड प्रभाव देने वाले स्तोत्र कोई व्यक्ति बिना सुने छोड़ दे तो यही कहा जा सकता है कि वह जगत की माया में ही डूब चुका है। हमारा निवेदन है, इस रत्न रूपी स्तोत्र को हाथ से न जाने दे। जय श्री राधा कृष्ण। राजा नल का जब राज्य नष्ट हो गया था तब शनिदेव ने अपने एक प्रार्थना मंत्र का उपदेश दिया था। उसी नाम स्तुति से उन्हें पुनः राज्य उपलब्ध हुआ था। इस स्तुति से शनि की प्रार्थना करनी चाहिए। अगर किसी व्यक्ति को शनि की 7.5 या ढैया चल रहा हो, उसे इन शनिदेव के नामों वाले स्तोत्र का पाठ अवश्य करना चाहिए। इस स्तोत्र की फलश्रुति में वर्णन करते हुए शनिदेव कहते हैं, जो भक्त इस स्तोत्र में वर्णित मेरे नामों से मेरी स्तुति करता है, मैं उस पर अत्यंत प्रसन्न होता हूँ और मेरे कारण उसे भय का अनुभव स्वप्न में भी कभी नहीं होगा। शनिदेव को प्रसन्न करने वाला यह स्तोत्र रूपी उपाय कलयुग में दुर्लभ है। ऐसे दिव्य और रहस्यमय स्तोत्र हम आपके लिए लेकर आते रहते हैं, इसीलिए चैनल को सब्सक्राइब अवश्य कीजिएगा, वीडियो को अंत तक अवश्य देखें और वीडियो के अंत में जय शनिदेव कमेंट करना न भूलें। ऐसे रहस्यमय स्तोत्र अपने संबंधी जनों से भी शेयर करें। आइए सुनते हैं श्री शनि नाम स्तुति। ओम अथ श्री शनि नाम स्तुतिः। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्रजं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्रजं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्रजं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्रजं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्रजं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्रजं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्रजं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्रजं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्रजं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्रजं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्रजं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। ॐ अथ श्रीभविष्यपुराणे श्रीशनिनामस्तुतिः।